व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य तृतीयाध्यायस्य चतुर्थपादस्य पाठः सम्प्रति प्रचलति। अद्य लिङ्गः स्यूट् इति सूत्रस्य पूर्वं व्याख्यानं भवति। अनन्तरम् एतस्य अध्यायस्य च अद्य पूर्णता अपि भवति। लिङ्गः स्यूट् इति सूत्रस्य तात्पर्यं तावत् काशिकादृशा अस्माभिः स्थाप्यते। काशिकाकारः एतस्मिन् विषये वदति, लिङ् शब्दः अत्र लिङ्गादेशे स्थानिकत्वात् प्रयुक्तः। अर्थात् अत्र लिङ् शब्दः अत्र लिङ्गादेशेषु स्थानिकत्वात् प्रयुक्तः वर्तते। अतएव अत्र उच्यते लिङ्गादेशानां स्यूडागमः भवति इति एतस्य अर्थः जायते। लिङ्गः इत्यनेन स्यूट् इत्युक्ते केवलं तत्र सामान्येन यथा लिखितः अर्थः गृह्यते चेत् त्रलिङ्गस्थाने एव स्यूट् इत्यागमः स्यात्। अतएव लिङ् शब्दः अत्र लिङ्गादेशेषु स्थानिकभावात् प्रयुक्तः वर्तते। यत् स्थानिकभावेन तत्र लिङ्गादेशेषु तिवादिषु तत्र लिङ्त्वम् आगच्छति। अस्मात् हेतोः लिङ्गस्थानिनः लिङ्गादेशाः एव लिङ्त्वेन गृह्यन्ते इति कृत्वा अत्र लिङ्गस्थानिनाम् अर्थात् लिङ्गादेशानां स्यूडागमः भवति इति एतस्य अर्थः जायते। अत्र टकारः यः वर्तते तर्हि किम् अर्थः इति प्रश्नश्चेत् भवति चेत् तर्हि देशविध्यर्थः अर्थात् टित्वात् सः स्वकीयस्य उद्देश्यस्य आदौ भवेत्। अस्माद्धेतोः अत्र टकारः कर्तयतु आद्यन्तौ टक्तौ टिक्कितो यस्य तस्य क्रमात् आद्यन्तावयवस्था इति तत्र परिभाषासूत्रं वर्तते। तेन टित्वात् अत्र लिङ्गादेशानाम् आदौ अयं सियट् आदेशः प्रवर्तते। उकारः किमर्थः अत्र वर्तते? सियुट् इति उकारः अपि अस्ति, तो उच्यते उकारः अत्र उच्चारणार्थः। अत्र प्रयोगः पचेत पचेयतां पचेरन् पक्षेश्च पक्षीयास्तां पक्षीरन् एवं रूपेण अत्र प्रयोगाः दत्ताः सन्ति। प्रयोगाणां सिद्धिः हेतुः भवन्तः सर्वे जानन्ति, तस्मात् हेतोः तद्विषये चर्चा न क्रियते। यतोहि अस्माकं मुख्यम् उद्देश्यं वर्तते महाभाष्यव्याख्यानं। तस्मिन् विषये वयं प्रवर्तामहे। अत्र भाष्यदृष्ट्या एतस्य सूत्रस्य कीदृशं व्याख्यानम् इति वयं विचारयामः। पूर्वं वार्तिकं वर्तते यासुडादेः सीयुट् प्रतिषेधः। यासुडादेः सीयुटः प्रतिषेधो वक्तव्यः। चुनियुः सुनियुः लिङ्गः सीयुट् इति सीयुट् प्राप्नोति। लिङ्गः सीयुट् इति सामान्येन एव विहितं वर्तते। अतः यत्र ये केऽपि लिङ्गादेशाः सन्ति ते तत्र तिप्तझि सिप्तस्थां युग्मस्मिति भवतु एते भवन्तु, अथवा तत्र तङः भवन्तु। सर्वेषां तत्र उद्दिश्य सर्वान् उद्दिश्य अत्र स्यूट् इति आगमस्य प्राप्तिः वर्तते। अतः यासुडादेः स्यूटः प्रतिषेधः वर्तते। यासुट् प्रभृतयः ये आगमः सन्ति
तद विषय तत्र सियुटः प्रतिषेधः वक्तव्यः, अर्थात् तत्र सियुट न भवेत्। यथा अत्र चीचैने धातुः वर्तते, स्वादिगणे पठितः अयं धातुः। तत्र चिनेतु चिनोति चिन्वतः चिन्वन्ति इति रूपं, चिनुतः चिन्वन्ति इति रूपं भवति। अत्र लिङ्लकारे चुनियात्, तत्र चिनुयात् चुनियातां चुनियुः इति रूपं जायते। अत्र कथं न भवति सियुट् आदेशः इति विषये अत्र चिन्तनं वर्तते। अत्र लिङ्गः सियुट् इति सुयट् अपि प्राप्नोति, कथं न भवति इति विषये तत्र प्रश्नः सञ्जायते। तदुच्यते न वा वाक्यापकर्षात्। एतस्मिन् विषये एतद् न वक्तव्यम् इत्यर्थः। तत् सियुट् इति आदेशस्य प्राप्तिः अत्र न करणीया। कथं न वा वक्तव्यः, किं कारणं? वाक्यापकर्षात्। वाप्यापकर्षात् यासुट् सियुटं बाधिष्यते। तत्र वाक्यापकर्षात्, वाक्यस्य अपकर्षात्। वाक्यस्य अपकर्षात् इत्यस्य किं तात्पर्यं वर्तते? वाक्यस्य यासुट् विधिवाक्ये नापकर्षः। वाक्यस्य यासुट् विधिवाक्ये तस्य अपकर्षः न भवति। तत्र अपकर्षः नाम तत्र बाधनम्। वाक्यापकर्षात् यासुट् सियुटं बाधिष्यते। वाक्यापकर्षात् माने बाधनं भवति इत्यर्थः। अपकर्षः बाधनम्। विनापि विरोधेन सामान्य विधिर्विशेष विधिना बाध्यते, तक्रेणेव दधीति भावः इति कैयटः स्पष्टयति एतस्य तात्पर्यम्। एवं नास्ति यदा उभयोः बाधा स्यात् तदैव तत्र बाध्यबाधक भावः भवेत्। बाधं विनापि तत्र बाधा दृश्यते, विरोधं विनापि बाधा दृश्यते। यतोहि अत्र परस्मैपदानाम् इति परस्मैपदेषु धातो याशुट् परस्य धातु गुच्च इति सूत्रेण अत्र परस्मैपदिनः उद्देश्य अत्र याशुडागमः प्राप्तिः वर्तते। लिङ्गम् उद्देश्य अत्र सियुट् इत्यस्य प्राप्तिः वर्तते। उभयोः विरोधाभावात् उभयोः प्राप्तिः भवितुम् अर्हति। फलतः अत्र कथं विरोधः इति प्रश्नः इति विषये अत्र वार्तिककारः वार्तिकं प्रस्तुतवान्। न वा वाक्यापकर्षात्, वाक्यापकर्षात् यासुट् सियुटं बाधते। यतोहि अत्र बाधकत्वेन अत्र प्रवर्तते सियुट् यासुट्, सः तत्र यासुडागमः सियुडागमं प्रबाध्य तत्र प्रवर्तते इति कृत्वा अत्र वाक्यापकर्षात् यासुट् सियुटं बाधिष्यते इत्युक्तवान्। एवमेव विनापि विरोधेन सामान्य विधिः विशेष विधिना बाध्यते। अत्र सामान्य विधि याशुडागम विधानम्, विशेष विधि अत्र सामान्य विधि अत्र सियुडागम विधानम्, विशेष विधि अत्र वर्तते याशुडागम विधानम्। तो सामान्य विधि यह वर्तते सियुडागम विधि, तम विधिं प्रबाध्य अत्र याशुड् विधि अत्र भवति। यथोहि अत्र बाधं विना अपि एतस्य उदाहरणं वर्तते। सर्वेभ्यो ब्राह्मणेभ्यो दधिदीयताम् तक्रम कौण्डिन्याय इति, तक्र कौण्डिन्यन्याय इति वर्तते। तेन न्यायेन यद्यपि दधिदाने सत्येपि तक्रदानं कौण्डिन्याय भवितुमर्हति, किन्तु अत्र तक्रदानं विशेष विधानं वर्तते, दधिदानं सामान्य विधानं वर्तते। अतः अत्र विशेष विधिना सामान्य विधि दधिदानस्य अत्र बाध्यते। फलतः अत्र कौण्डिन्याय तक्रमेव दीयते, दधि न दीयते। तथैव अत्र यद्यपि लिङ्गम् उद्दिश्य अत्र सियुटः विधानं वर्तते, परस्मैपदिनः उद्दिश्य अत्र याशुड् विधानं वर्तते, तथापि अत्र यासुड् विधानं विशेष विधानं, सियुड् विधानं सामान्य विधानं। फलतः अत्र सामान्य विधिं सियुड् विधिं विशेष विधि याशुड् विधि बाधते इत्यनेन सिद्ध्यति। एवं अग्रे तत्र विचारः भवति। शुट् तिथोस्त्वप
सुट्तिथोस्त्वपकर्ष विज्ञानम् सुटोपि इदानीं तिथोरपकर्षो विज्ञायेत। कृषिष्ठ कृषिष्ठः कृषिष्ठ कृषिष्ठः। अत्र भाष्ये सुटोपि सुटः अपि अत्र शुडपि एव रूपेण कर्तव्यं। सुटः अपि अत्र षष्ठी कथं वर्तते एतस्मिन् विषये कैयटः नागेशः कथयति कर्तरि षष्ठी अत्र वर्तते। कर्मणः अनुपदानात् उभय प्राप्त्यभावः। कर्मणः अनुपदानात् अत्र उभय प्राप्ति नास्ति। तस्मात् हेतुः अत्र कर्तृकर्म कृति सूत्रेण अत्र सुपः अपि इत्यत्र सुपोपि इदानीं तिथोः अपकर्षः। अपकर्षः इति योगे अत्र सुटः इत्यत्र षष्ठी विभक्ति भवति। तत्र कर्तरि षष्ठी अत्र वर्तते। शुट् कर्तृकः स्यूटः बाधा स्यात् इति तस्य तात्पर्यम् आयाति। अग्रे तत्र वार्तिकं वर्तते अनादेश शुड् वचनम्। अनादेश शुड् वक्तव्यः। कृषीयास्तां कृषीयास्थां तकार थकारादेर लिंगः इति शुट् न प्राप्नोति। अत्र लिंगः शुड् विधानं नास्ति। तो लिंगः शुड् अत्र अनादेश शुड् वक्तव्यः। अनादेशनां तत्तिथोः इति सप्तमी मन्यते। ततः तदादि विधिं सद्भावात् तकार थकारादेरेव लीडादेशस्य सुट् स्यात् कृषिष्ठ इत्यादौ इति भावः इति व्याख्यानं कैयटः करोति। सः कथयति अत्र तकारं थकारम् उद्दिश्य तिथोः अत्र शुट् तिथोः इत्यत्र तिथोः इति तत्र सप्तमी विभक्ति षष्ठी नाति। अर्थात तकारे थकारे परे अत्र तयोः सुडागमः तकार थकारादेः लिंगः तकार अत्र लिंगः इत्यस्य अनुवृत्तिर्भवति शुट् तिथोः इत्यत्र। तेन तत्र लिंगादेशस्य तकार थकार तकारादेः लिंगादेशस्य थकारादेः लिंगादेशस्य शुडागमः भवति। एवं रूपेण एतस्य स्वरूपं सिद्ध्यति। अग्रे तावत् पुनः एतस्मिन् विषये तत्र वार्तिककारः तस्य समाधानं प्रस्तौति। नवा तिथोः प्रधानाभावात् तद्विशेषणं लिङ्ग्रहणं नवा वक्तव्यम्। एवं न वक्तव्यं लिंगादेशस्य तकार थकारादेः लिंगः इति सूक्ष्म एवं रूपेण अत्र न भवितव्यं। नवा वक्तव्यं किं कारणं तिथोः प्रधानाभावात्। यतोहि तकार थकारस्य प्राधान्यं नास्ति। तिथौ अत्र प्रधानं तयोर्विशेषणं लिङ्ग्रहणम्। तिथौ अत्र प्रधानम्। अत्र भवता यदुच्यते तकारा थकारादेः लिंगादेशस्य सुट् स्यात् इति भवतः यत् कथनं वर्तते तेन तकार थकारयोः अत्र विशेषणत्वं भवति। अत्र तु अत्र कथयति तिथौ अत्र प्रधानाभावः भवति किन्तु तिथौ अत्र प्रधानं वर्तते तयोर्विशेषणम् अत्र लिङ्ग्रहणं वर्तते। नैवं विज्ञायते तकार थकारादेः लिंग इति। कथं तर्हि तकार थकारयोः शुड् भवति तौ चेत लिंगः एवं रूपेण वर्तते। तकार थकारयोः शुडागमः भवति तौ तकार थकारो चेत लिंगः सम्बन्धिनौ स्तः। एवं रूपेण एतस्य सूत्रस्य तात्पर्यं सम्यक्तया भगवता भाष्यकारेण अत्र विहितं वर्तते। अग्रे तावत् सूत्रमस्ति याशुट् परस्मैपदेषु दात्तो ङिच्च इति सूत्रं वर्तते। एतस्य व्याख्यानं विदधाति तावत् काशिकाकारः। अत्र लिंगः स्यूट् इत्यस्मात् लिंगः इत्यस्य अनुवृत्तिर्भवति। तेन परस्मैपद विषयस्य लिंगः याशुडागामः भवति स चोदात्तो भवति ङिच्च इति एतस्य सूत्रस्य अर्थः वर्तते। परस्मैपद विषयस्य लिंगः अर्थात यस्य लिंगः स्थाने परस्मैपदिनः आदेशाः भवन्ति तथा भूतः लिंगः याशुडागमः भवति। स परस्मैपद विषयस्य लिंगः। एवं रूपेण परस्मैपद विषयस्य लिंगः नाम लिंगस्थानिकस्य तिङः तत्र याशुडागमः भवति। स च उदात्तो भवति। स च उदात्तः भवति एवं ङिच्च भवति।
एतत् सूत्रं यथा पूर्वमेव उक्तं भाष्ये सीयुटः अपवादः। एतत् सूत्रं सीयुट इति आगमस्य अपवादः याशुट् भवति। आगमानुदात्तत्वे प्राप्ते ङित्त्वं तु लिंग एव विधीयते तत्र तत्कार्याणां संभवात्। सामान्येन आगमाः अनुदात्तः भवन्ति, यथा सीयुट् इति आगमः अनुदात्तः भवति, किन्तु याशुट् इत्यत्र सूत्रकारः वदति अयं यासुट् आगमः यः वर्तते सः उदात्तः भवति। अर्थात् तद्घटकाः यावन्तः स्वराः सन्ति ते सर्वेपि उदात्ताः भवन्ति। सर्वोदात्तत्वम् इति वक्तुं शक्यते। यद्यपि तत्र यासुट् इत्युक्ते केवलं यास् इत्येव अवशिष्यते, या घटकः आकारः एव तत्र यतोहि याशुट् इत्यत्र यः टकारः सः इति संज्ञकः तत्र आदौ विधानार्थम् उद्देश्यस्य आदौ विधानार्थं वर्तते। उकारः तावत् तत्र अत्रापि उच्चारणार्थं तस्य किमपि अन्यत् प्रयोजनं नास्ति। अतएव स्यूटः अपवादः आगमानुदात्तत्वे प्राप्ते तत्र उदात्तत्वमत्र कृतं वर्तते। ङित्त्वं तु लिंग एव विधीयते। तो ङित्त्वं तु लिंगः एव विधीयते, तत्र लिंग एव ङित्त्वं भवति तत्र तत्कार्याणां संभवात्। यतोहि तत्र निरुद्देश्यानि कार्याणि तत्र प्राप्नुवन्ति तत्र तत्कार्याणां संभवात् नागमस्य, यतोहि तत्र आगमस्य कार्याणि न भवन्ति इति कृत्वा ङित्त्वं तत्र लिंगाः लिंगादेशानां भवति, न तु याशुटः भवति। नागमस्य एवं रूपेण उच्यते तावत् अत्र प्रयोगः अत्र दत्तः सन्ति कुर्यात् कुर्यातां कुर्युः इति। अत्र याशुटि कृते सति एते प्रयोगाः भवन्ति। स्थानिवद्भावादेव लिंगादेशस्य ङित्त्वे स्थिते याशुटः ङिद्वचनं ज्ञापनार्थं लकारस्य ङित्त्वम् आदेशानां न भवति। अत्र प्रश्नः भवति यतोहि लिंग यः लकारः वर्तते सः स्वयमेव ङित् वर्तते, लिङ्घटकस्य ङकारस्य संज्ञकत्वात्। तद्ङित्त्वं च स्थानिवद्भावेन याशुट् तिवादिष्वपि स्यात्, तेन तद् अवयवभूतस्य यासुटः अपि ङित्त्वं स्वतः एव स्यात्। तर्हि किमर्थम् अत्र ङिच्च इति लिखितं वर्तते इति प्रश्नः। तस्य विषये वदति स्थानिद्भावादे लिंगादेशस्य ङित्त्वे सिद्धे यत् आश्रयः कित् वचनम् अत्र भवति तेन ज्ञाप्यते लकाराश्रय ङित्त्वम् आदेशानां न भवति। अर्थात् लकाराश्रयं यद् ङित्त्वं टित्त्वम् आदिकं यद् वर्तते तत् सर्वम् आदेशानां भवति। एवम् अचिनवम् अकरवम् इत्येवं रूपेण अत्र एतौ प्रयोगो एतो अचिनवम् अकरवम् इति लङ् लकारस्य एतौ वर्तते। अतः अत्रैव अत्र गुणादिकम् अत्र जायते एवं रूपेण एतस्य तात्पर्यं वर्तते। तो एवं विचारः अत्र भाष्य किं नाम काशिका ग्रन्थे एतस्य सूत्रस्य भवति। अधुना वयं तत्र भाष्य कीदृशः विचारः इति विचारयामः। किमर्थं यासुटः ङित्त्वम् उच्यते इत्येव पूर्वं चिन्तनमस्ति। अर्थात् अत्र यासुट् परस्मै पदेषु दात्तो ङिच्च इत्यत्र ङित् इति कथनं किमर्थं वर्तते। यासुटः ङित्त्वं क्रियते किं प्रयोजनं पिदर्थम्, अर्थात् पित्त्वं न स्यात्। पिति वचनानि प्रयोजयन्ति, अर्थात् पित् वचने सति अत्र ङित्त्वं तस्य न भवितुमर्हति। यतोहि तत्र भाष्यकारेण एकत्र उक्तं घित् च पित् न पित् च ङित् न। अतएव अत्र यत् पित् वर्तते ङित्त्वं न भवितुमर्हति। अतः तस्य ङित् विधानार्थम् अत्र पृथक्तया ङित् ग्रहणं कृतं वर्तते। पिदर्थं पीति वचनानि प्रयोजयन्ति। अथ किमर्थम् उदात्त वचनं क्रियते। उदात्त किमर्थम् उदात्त वचनं च उदात्त इत्युच्यते किं प्रयोजनं पिदर्थमेव वर्तते। कथम् आगमा उदात्तार्थं वा अथवा तर्यापिति आचार्यः आगमाः अनुदात्तः भवन्ति। तर्हि अत्र तत्र यासुट् इति आगमः अनुदात्तः न स्यात्, उदात्तः भवेत्। एतदर्थम् अत्र उदात्तम् इति कथनं वर्तते। अथवा एतद् ज्ञाप्यते आचार्यः आगमः अनुदात्तः भवन्ति इति ज्ञाप्यते। असद् यस्मिन् प्रयोजने ज्ञापकं भवति उक्तं चैतत् यासुटः गीतवचनं पिदर्थम् उदात्तवचनं च। यासुटः गीतवचनम् अत्र वर्तते, पिदर्थमपि वर्तते, उदात्तवचनमपि वर्तते। अत्र प्रश्नः भवति शक्यम् अनेन वक्तुम्
अर्थात एतद् वक्तव्यं भवति। याशुट् परस्मैपदेषु भवति अपि च लिङ् भवति। अपि च लिङ् भवति अर्थात लिङ्गवद् भवति अर्थात तत्रङ्गित् भवति। सः अयमेव एवं लघ्येष्या न्यासेन सिद्धे सति यद्गरीषायं यत्नम् आरभते तद्ज्ञापित आचार्यः आगमाः अनुदात्ताः भवन्ति इति। अर्थात यासुट् प्रसिद्धेषु भवति अपि च लिङ् भवति सः अयमेव लघि एवं रूपेण सूत्रं स्यात्। अर्थात याशुट् परस्मैपदेषु ङिच्च इति सूत्रं स्यात्। उदात्त इति ग्रहणं किमर्थं क्रियते तत्र यत् उदात्त इति ग्रहणमत्र सूत्रकृतं वर्तते तेन आचार्यः ज्ञापयति यदि आगमाः अनुदात्ताः भवन्ति ये आगमाः ते सर्वेपि अनुदात्ताः भवन्ति एवं रूपेण एतस्य सूत्रस्य चिन्तनम् अत्र भाष्ये दत्तं वर्तते। अग्रे तावत् सूत्रं वर्तते आतः। आतः इति सूत्रम्। कः अर्थः एतस्य सूत्रस्य भवति इति तावत् चिन्त्यते। अत्र आतः इति सूत्रे सिचः अनुवृत्तिः भवति। सिच् ग्रहणम् अत्र अनुवर्तते। सिजभ्यस्त विधिभ्यश्च इति सूत्रात् अत्र सिच् ग्रहणम् अनुवर्तते। अर्थः कः भवति सिच आकारान्ताच्च परस्य झेर् जुस आदेशो भवति इति सूत्रार्थः। अर्थात आकारान्तात् सिचः आकारान्त से आकारान्तात् सिचः परस्य आकारान्तात् धातोः सिचः परस्य झेर् जुस् इति आदेशः भवति। कथम आभ्याम आनन्तर्यम् अर्थात सिचः आकारान्ताच्च अनयोः आनन्तर्यं कथं स्यात् इति पंचमी वर्तते। तो पंचम्याः यत्र श्रवणं तत्र तस्माद् तरस्य इति सूत्रेण अत्र अव्यवहित परस्य ग्रहणं भवति। तो अत्र व्यवहित परस्य व्यवधान तत्र कथं भवितुम् अर्हेत् इति प्रश्नः। यतो हि अत्र सत्ता विचारणार्थक यः विद धातुः भवति आत्मनेपदित्वात् असंभव एव तत्र झि इत्यस्य असंभवत्वं तस्य लाभार्थम् अत्र एवं ग्रहणम् अत्र भवति न एवं क्षम्यताम्। तो आतः सिचा व्यवधानं भवति। यतो हि आतः इत्यत्र पंचमी अकारान्तात् इति वर्तते तथा सिच तदनन्तरं तत्र भवति झि इति। तो सिचः आकारान्ताच्च परस्य झेर् जुस् इति आदेशः कथं भवितुमर्हति इति प्रश्नात् कथम् आनन्तर्यम् उच्यते। सिचः लुकि कृते प्रत्ययलक्षणे सिचः अनन्तरः श्रुत्या चाकारान्तात् इति। अर्थात् सिचः लुकि कृते प्रत्ययलक्षणे सिचः अनन्तरः प्रश्नः भवति सिच् यतो हि सिचः लुक् भवति। यदा लुक् भवति तर्हि सिचः अभावः तर्हि आकारान्तात् परः अत्र झि भवितुम् अर्हति। तर्हि कः दोषः इति प्रश्नः। उच्यते अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सिचम् आदाय अत्र सिचः अत्र व्यवधानं भवितुम् अर्हति। श्रुत्या च आकारान्तात् इति वर्तते। अतः अत्र श्रुत्यात् आकारान्तात् परस्य झेर् जुस् इति एव रूपेण आदेश भवितुम् अर्हति। तेन अदुः अघुः स्थुः इति अत्र वर्तते। प्रश्नः भवति आतः इत्यत्र आत् इति तकारः किमर्थः वर्तते इत्येव प्रश्नः। तस्मिन् विषये उच्यते तकारः अत्र केवलं सामान्यतया सम्यक्तया उच्चारणार्थं वर्तते। अतएव मुखसुखार्थः इत्युक्तमस्ति। पूर्वेण विसिद्धे नियमार्थं वचनात् आत एव सिल्लुगन्तात् नानस्मात् अर्थात अत्र सिजभ्यस्य विधिभ्यस्य इति सूत्रेणैव चेत् अत्र स्यात् जुसादेशः झेः स्थाने। पुनः एतत् सूत्रं किमर्थं कृतं वर्तते पूर्वेण विसिद्धे नियमार्थम् एतद् वचनं वर्तते। आत आकारान्तात् परस्यैव सिचः सिलुगन्तात् झेः जुस् भवतु अन्यस्मात् न भवतु अतएव अभूवन् इत्यत्र न भवति। यतो हि अत्र सिचः लोपः नास्ति। तो प्रत्ययलेक्षेण जुस् प्राप्तः प्रतिषिध्यते तुल्यजातीय पक्षत्वात् नियमस्य अत्र प्रत्ययलक्षणेन जुस् प्राप्तः अत्र प्रतिषिध्यते मतलब तुल्यजातीयापेक्षत्वात् अत्र यतो हि अत्र सिचः श्रवणं वर्तते। अतः नहीं सिचः लुक् अत्रापि अस्ति तर्हि कथं न भवति इति तत्र प्रश्नः जायते। तो अत्र
अत्रापि अभूवन् इत्यत्र प्राप्तिः वर्तते, किन्तु अत्र किमस्ति, आतः परस्य नास्ति, आकारान्तात् परस्य न, ऊकारात् परस्य वर्तते, अस्मात् हेतु अत्र न भवति। श्रूयमाणे हि सिच् भवत्येव अकार्षु अकार्षु, यत्र सिचः श्रवणं वर्तते तत्र भवितुम् अर्हति। एवम् अत्र एतस्य सूत्रस्य व्याख्यानम् अत्र काशिका ग्रन्थे विहितं वर्तते। साम्प्रतं वयं पश्यामः भाष्यग्रन्थं, भाष्ये कीदृशः विचारः अत्र वर्तते। भाष्ये तावत् किमिदं जुसि आकार ग्रहणं नियमार्थं, जुसि विषय तत्र आता इति आकार ग्रहणं किमर्थं, नियमार्थं वर्तते। आहोषित प्रापकं, नियमार्थं वर्तते, प्रापकं वा वर्तते। किम अस्ति, किमर्थम् इदं तत्र आकार ग्रहणं वर्तते आता इति प्रश्नः। अत्र विषये तत्र भाष्यकारः कथयति कथं च नियमार्थः स्यात्, कथं प्रापकम्, अत्र नियमार्थं कथं भवति, प्रापकं कथं भवति। एतस्मिन् विषये उच्यते यदि सिज् ग्रहणम् अनुवर्तते ततः नियमार्थम्, यदि सिज् ग्रहणं नियम तत्र अनुवर्तते, सिज् ग्रहणं सिजभ्य विधिभ्यश्च इति सूत्रात् तत्र सिज् ग्रहणम् अनुवर्तते चेत् तत्र यः नियमार्थं स्यात्। अस्य ग्रहणं नित्यं चरित तर्हि प्रापकं स्यात्। प्रश्नः भवति कश्चात्र विशेषः, अत्र उभय पक्षे तत्र विशेषः कः वर्तते, सिज् अनुवर्तने कः विशेषः, निवर्तने कः विशेषः इति उभयत्र प्रश्नः जायते। एतस्य विषये स्वयं काशिका नारायण तत्र वार्तिककारः कथयति जुस्याकार ग्रहणं नियमार्थमिति चेत् सिज् लुक् ग्रहणम्, अर्थात् जुसि विषये, जुष विधान विषये आकार ग्रहणम् अत्र नियमार्थम् इति मन्यते, तदा सिच् लुक् ग्रहणं करणीयं, सिचः लुक् ग्रहणं भवति। जुसि आकार ग्रहणं नियमार्थम् इति चेत् सिच् लुक् ग्रहणं कर्तव्यम्। आतः सिच् लुगन्तात् एव रूपेण कथनीयं स्यात्, अर्थात् सि लुगन्तात्, आतः सिज् लुगन्तात् परस्य झेः स्थाने जुसि यदि आदेशः भवति इत्यर्थः स्यात्। इयमाभूत् अकार्षु अहार्षु इति अत्र न भवेत्। यतोहि अत्र सिचः श्रवणं वर्तते, अत्र नाकारान्तात् सिज् विहितः वर्तते, नापि परा रेफेण व्यवधानात् जुस् न स्यात्। एवं रूपेण अत्र प्रश्नः सञ्जातः इत्यस्य विषये। तर्हि अत्र नियमार्थता कथं भवति, कथम् एतस्य रूपं जायते, इस विषये कैयटः सम्यक्तया विचारयति। कैयटः कथयति ननु यदि अकार्षु इत्यादौ अपि नियमः स्यात् तदा पूर्वसूत्रेण सृजन्तात् जुस् विधानम् अनवकाशं स्यात्। तत्र यदि अकार्षु इत्यादौ अपि नियमः स्यात् तदा पूर्वसूत्रेण सृजन्तात् जुसि विधानम् अनवकाशं स्यात्, सावकाशं न स्यात्, अनवकाशं स्यात्, सावकाशं न स्यात्। नैष दोषः तु अनवकाशत्वात् अपवादत्वात् विधिबाधकः स्यात्, नियमार्थं कथं भवति इति प्रश्नः। उच्यते नैष दोषः अगुः अस्थु इत्यादेः अवकाशस्य संवेदतो। अगुः इत्यत्र अस्थु इत्यत्र यत् सिचः लोपः वर्तते तत्र एतस्य अवकाशः वर्तते। विषय विभागश्च न लभ्यते, विषये विभागः तत्र न प्राप्यते। यतः अकार्षु इति जुस् भवति, अभूवन् इत्यत्र तु न भवति। यद्येवं पूर्वसूत्रस्य ग्रहणम् अकृत्वा आतः सिच् इति वक्तव्यं स्यात्, किन्तु एवं स्वरूपं तस्य नास्ति। अतः अत्र ज्ञायते उत्तरत अत्र आत इत्यस्यापि अनुवृत्त्यर्थः योग विभागः करणीयः, अथवा योग विभागः अत्र नियमार्थत्वाय अपि स्यात्। अस्य हि नियमार्थत्वे उत्तरत्र लङ्ग्रहणं तत्र कर्तव्यं न भवति। एवम् अत्र समाहितं कैयटेन। एतस्यैव समाधानम् अत्र सामान्यरूपेण नागेशेनापि विहितं वर्तते। अतएव अत्र भाष्यकारः कथयति बहुतूनाम् अत्र अकार्षु अहार्षु इत्यत्र विषये तथा कृतं वर्तते, किन्तु अत्र प्रापकं किं वर्तते, प्रापक इत्यस्य किं स्वरूपम्। अस्तु तर्हि प्रापकम् इत्यत्र तर्हि प्रापकं कथं भवति। प्रापकम् इति चेत् प्रत्ययलक्षण प्रतिषेधः, प्रापकम् इति चेत् प्रत्ययलक्षणस्य प्रतिषेधः वक्तव्यः। अभूवन् इति प्रत्ययलक्षणेन जुषः भावः प्राप्नोति, एवं रूपेण अत्र करणीयम्। प्रत्ययलक्षणे अत्र जुस् भावः अत्र प्राप्नोति अभूवन् इत्यत्र। उच्यते एवकारकरणं च, कर्तव्यम्। लङ्गः शाक्टायनस्यैव इति नियमार्थे पुनः सति
नार्थ एव करणेन अर्थात यदा अत्र प्रापकं मन्यते तदा एतस्याम् अवस्थायाम् एवकार करणीयं भवति। एवकार करणं च कर्तव्यं लङ्गाशाक्टायनस्यैव एव रूपेण। नियमार्थे पुनः सति नार्थः एवकार करणीयं। प्रापकम् इत्युच्यते तदा एवकार करणीयः भवति। यदा अत्र नियमार्थः न क्रियते प्रापकत्वान् तस्य ग्रहणं क्रियते तर्हि एवकारकरणस्य आवश्यकता एव नास्ति। एवम् अत्र सम्पादितं भगवता भाष्यकारेण। अग्रे तत्र पुनः शङ्का भवति ननु च प्रापकेऽपि सति सिद्धे विधिः आरभ्यमाणा अन्तरेण एवकारं नियमार्थः भविष्यति। प्रापकावस्थायाम् अपि सिद्धान्ते भी प्रापकेऽपि सति सिद्धे विधि आरभ्यमाणः अन्तरेण एवकारं नियमार्थः भविष्यति इति प्रश्न तत्र प्रश्नः सञ्जातः। तस्मिन् विषये उच्यते इष्टतो अवधारणार्थः तर्हि एवकारः। इष्टतः अवधारणः तर्हि एवकारः अत्र कर्तव्यः। यथैवं विज्ञायते लङ्गाशाक्टायनस्य इति मैवं विज्ञायि लङ्ग एव शाक्टायनस्य एवं न भवति। लङ्गाशाक्टायनस्य इत्येव उच्यते। अनेन किं भवति किञ्च स्यात् उच्यते लङ्गाशाक्टायनस्य न स्यात् अधुः अयुः अधुः अस्थु अत्र संज्ञा लुङः न स्यात् तत्र एवं तो उच्यते वदे लङ् ग्रहणं च अत्र कर्तव्यं भवति। अर्थात् लङ्गः झि स्थाने जु स्यात् लुङः स्थाने न भवति। लङ्गः शाक्टायनस्यैव इति नियमार्थः पुनः सति नार्थः लङ् ग्रहणेन आतो ङित इति वर्तते न चास्य आकारात् अनन्तरः ङित् अस्ति अन्यततः लङ्गः। आकारात् अनन्तरः ङित् तत्र लङ्गः विहाय न कुत्रापि वर्तते अतः तस्य आवश्यकता नास्ति इति समाहितम्। अग्रे तत् लिख्यते अस्तु तर्हि नियमार्थमेव सूत्रं स्यात्। ननु चोक्तं जुषि आकारग्रहणं नियमार्थम् चेत् शीलुग्रहणं करणीयम् इति भवता पूर्वं प्रोक्तम् आसीत्। तस्य समाधानस्य का गतिः स्यात् इति प्रश्नः उच्यते। नैष दोषः तत्र दोषः नास्ति। कथं तुल्यजातीयस्य नियमः तुल्यजातीय नाम समानजातीय समान उद्देश्यकस्य समान निमित्तकस्यैव तत्र नियमः भवति। कस्य तुल्यजातीयः यो द्वाभ्याम् अनन्तरः आतश्च सिचश्च द्वाभ्याम् अनन्तरः यः कथितः वर्तते। यतोहि आतः परस्य सिचः परस्य इति यत् द्वाभ्याम् अनन्तरः इत्युक्तं वर्तते तस्मिन् विषये अत्र प्राप्यते। अग्रे किमस्ति तत्र अग्रे उच्यते अत्र ननु चोक्तं जुषि आकारग्रहणमर्थं चेत् शीलग्रहणम् इति तदा उच्यते नैष दोषः तुल्यजातीयस्य नियमः कस्य तुल्यजातीयः यः द्वाभ्याम् अनन्तरः अव्यवहितः विधीयते आतः परस्य सिचः परस्य झेः जुस् इति यः रूप तत्र अर्थः वर्तते तत्र तस्मिन् दृष्ट्या एवं भवितुमर्हति। अग्रे तावत् उच्यते अथ त्यजेव कार्यकरणं नैव कर्तव्यम्। अत्र तदा अथ तत् एव कार्यकरणं नैव कर्तव्यं भवति। नियम पक्षे कर्तव्यं च उच्यते। प्रश्न तत्र कर्तव्यं च अर्थात एव कार्यमपि करणीयं। किमर्थं किं प्रयोजनं वर्तते उत्तरार्थ उत्तरसूत्रेषु अनुवृत्त्यर्थं तथा क्रियते। लिट् च लिङ्गाशिषि आर्धातुकमेव यथा स्यात्। लिङ्लकारः लिङ्गाशिषि आर्धातुक लिङ्गाशिषि सूत्रेण लिट् च लिङ्गाशिषि इति आर्धातुकमेव यथा स्यात्। इतरथा वचनात् आर्धातुक संज्ञा स्यात्। लिङ्ग्रहणेन च पूर्वग्रहणात् सार्धातुक संज्ञा स्यात्। इष्यते अत्र आर्धातुक संज्ञा एव रूपेण अत्र प्रतिपादितम्। अग्रे तावत् अथ लङ् ग्रहणं नैव कर्तव्यम्। अत्र सूत्रे लङ्गः ग्रहणं न भवेन्न इति अत्र कथनं वर्तते। अग्रे तावत् विचारः भवति यत् लङ् ग्रहणं नैव कर्तव्यम् इति प्रश्नः। समाधानं कर्तव्यं च अर्थात् तत्र लङ् ग्रहणं करणीयं। किमर्थं करणीयं किं प्रयोजनं तस्य वर्तते। लङ्गेव यो लङ् तत्र यथा स्यात्।
अर्थात लंगस्थानिका एव यत्र लंग भव तत्र स्यात् लंगवद् भावेन यत् कार्यं लंगुद्देशकं तत्र न भवेत् इति विषये अत्र लंग्रहणं तत्र कर्तव्यं वर्तते इति अत्र समाहितम्। अग्रे सूत्रं वर्तते यत् महाभाष्यस्य एतस्य अध्यायस्य पादस्य च अन्तिमं सूत्रमस्ति। पादस्य अन्तिमं सूत्रं तु न एतस्य तृतीयाध्यायस्य भाष्यस्य अन्तिमं सूत्रं वर्तते आर्धात्मकं शेषः। आर्धात्मकं शेषः इति सूत्रस्य अर्थस्तावत् कृतो वर्तते एतस्मिन् काशिका ग्रन्थे यत् तिङः शीतश्च वर्जयित्वा अन्यः प्रत्ययः शेषः धातु संशब्देन विहितः आर्धातुक संज्ञः भवति। तात्पर्यं किमस्ति? तो यह एवं तिङः शीतश्च वर्जयित्वा अर्थात तिङ प्रत्ययानां शीत प्रत्ययानां च अत्र सार्वधातुक संज्ञा भवति। तिङशित् सार्वधातुकम् इति सूत्रेण फलतः तिङ प्रत्ययान् शीत प्रत्ययान् वर्जयित्वा यः अन्यः धातुः विहितः प्रत्ययः स एव शेषत्वेन उच्यते। यतो हि शेष पदार्थः का उक्ताद् अन्यः शेषः, अनेन शेष पदार्थः ज्ञायते। तो अत्र धातु संशब्दनेन विहितः अर्थात धातुम उद्देश्य धातु इत्याधिकारे विहितः यह प्रत्ययः यह तिङ भिन्नः शीत भिन्नश्च वर्तते तस्य आधातुक संज्ञा भवति इति सूत्रस्य अर्थः जायते। तेन लविता लवितुम लवितव्यम्। तो लविता अत्र त्रिच प्रत्ययः, लवितुम इत्यत्र तुमुन् प्रत्ययः, एवमेव तत्र लवितव्य वितरतव्य प्रत्यय ते सर्वेऽपि प्रत्ययाः तत्र प्रसिद्धाः वर्तन्ते। तर्हि तिङशित् भिन्नाः अपि लुञ् धातोः वर्तन्ते विहिताः, अतः तेषाम् आर्धातुक संज्ञा भवति। धातुः इत्येव अनेन वृक्षत्वं वृक्षता लुभ्यां लुभिः जुगुप्सते अत्र एतेषां तत्र आर्ध वृक्षत्वम् इत्यत्र त्वल् प्रत्ययः, वृक्षा इत्यत्र तल् प्रत्ययः, एवं लुभ्याम इत्यत्र सुप् प्रत्ययः, लुभि इत्यत्रापि सुप् प्रत्ययः, जुगुप्सि इति सन् प्रत्ययः। एते प्रत्ययाः यद्यपि अत्र वर्तन्ते तथापि एते धातोः विहिताः न सन्ति। लुभ्याम लुभिः इत्यत्र लुनाति इति लुः एव रूपेण कृदन्तः शब्दः सः तत्र धातु संज्ञकः न भवति अपितु सुप् भवति। एवमेव जुगुप्सते इत्यत्र सन् प्रत्ययः यः वर्तते गुप् धातोः तत्र यद्यपि विहितः भवति तथापि एतस्य तत्र जुगुप्सते इत्यस्य न भवति एव रूपेण अत्र विचारः सञ्जातः। तो धातोः अधिकारे एतस्य विधानं नास्ति। धातोः विहितः वर्तते किन्तु धातोः इत्यधिकारे नास्ति इति कृत्वा तस्यापि तत्र आर्धातुक संज्ञा न भवति इति रूपेण अत्र प्रतिपादितम्। अग्रे तावत् भाष्यग्रन्थे एतस्य विषये विचारः जायते। नारायण भाष्यकार अत्र कहते आर्धातुक संज्ञायां धातु ग्रहणम्, आर्धातुक संज्ञायां धातु ग्रहणं करणीयम्। आर्धातुक संज्ञायां धातु ग्रहणं करते धातोः परस्य आर्धातुक संज्ञा, धातोः परस्य धातोः विहितस्य यः प्रत्ययः तस्य आर्धातुक संज्ञा भवति। इह माभूत् वृक्षत्वं वृक्षता अतः धातोः विहितत्वं नास्ति, अत्र धातोः परस्य वापि नास्ति। अतः क्रियमाणे चापि धातु ग्रहणे स्वादि प्रतिषेधः, स्वादीनां प्रतिषेधः वक्तव्यः। इह माभूत् लुभ्यां लुभिः अतः क्रियमाणेपि धातु ग्रहणे करणेपि ते स्वकीयं लेखादिकं यत्किमपि अस्ति तस्यापि संशोधनं तैर्न विहितं वर्तते इत्यर्थः। तो क्रियमाणेपि धातु ग्रहणे स्वादि प्रतिषेधः स्वादीनां प्रतिषेधः वक्तव्यः। इह माभूत् लुभ्यां लुभिः अत्र
धातु यद्यपि धातुत्वम् अत्र वर्तते, अतः अत्र धातु ग्रहणे क्रियमाणे अपि स्वादिक् प्रतिषेधः वक्तव्यः। लोभ्यां लोभी इत्यत्र भ्यां भीस् एते प्रत्ययाः न भवन्तु इति प्रश्नः। एतस्य विषये तत्र भाष्यकारः प्रतिपादयति। अनुक्रांतापेक्षम शेषग्रहणम्। अनुक्रांतापेक्षम, अनुक्रांतापेक्षम इत्यस्य किं तात्पर्यम्? ये प्रत्ययाः तिंशित वर्जिताः, ये प्रत्ययाः तिंशित वर्जिताः ते आर्धातुक संज्ञकाः भवन्ति, न तु अनुकृंस्यमानाः ये प्रत्ययाः ते भवन्ति। एवमपि अग्नि काम्यति वायु काम्यति इत्यत्रापि न प्राप्नुवन्ति। तस्मात् धातु ग्रहणं कर्तव्यं भवति। एवं रूपेण सामान्येन अत्र भवता भाष्यकारेण प्रतिपादितं। तत्रापि अग्रे भाष्यकारः चिन्तयति तत्तर्हि धातु ग्रहणं कर्तव्यं वा? अर्धातुकं शेषः इत्यत्र धातु ग्रहणं करणीयं वा? उच्यते न कर्तव्यम्। तृतीय परिसमाप्ते धात्वधिकारः प्रकृतो वर्तते। प्रकृते यादृशं तस्य तात्पर्यवर्णनं वर्तते, तस्य विषये तच्चिन्तनं भगवता भाष्यकारेण विहितम्। अग्रे तावत् एतस्मिन् विषये विचारः भवति यत् धातुग्रहणं कर्तुं न कर्तव्यम्। तृतीये परिसमाप्ते धात्वधिकारः प्रकृतः अनुवर्तते। तेनैव अत्र स्यात्। क्व प्रकृतः? धातोरेकाचो हलादेः संव्यवहारेयम् इति सूत्रेण धातु इत्यधिकारः प्रचलति। एवमपि श्री काम्यति भू काम्यति अत्र प्राप्नोति। यतो श्री धातु इत्यादेः अत्र नास्ति। एवं रूपेण अत्र अग्रेपि तथैव चिन्तनं भवति। एवमपि श्री काम्यति भू काम्यति इति प्रयोगः प्राप्नुयात्। अत्रापि तत्र तथा प्रत्ययः भवितुमर्हति। उच्यते तद्विधानात् सिद्धम्। तद्विधानात् अर्थात् धातोः विधानात् सिद्धं भवति। विहित विशेषणं धातु ग्रहणम्। अत्र धातु ग्रहणं विहित विशेषणं तो धातोर् विहितस् इति अर्थस्य। धातोर्यः विहितः तो धातोरे विहितः संकीर्त्य धातोरित्येवं तत्र आयान्तु। एवं रूपेण अत्र कथितं वर्तते। इत्थम् अग्रे तत्र यह विचारः अत्र सञ्जातः यत् तद्विधानात् सिद्धम् अर्थात् धातोः विहित विशेषणं धातु ग्रहणं धातोर्योः विहिता तस्य एवं रूपेण अर्थः क्रियते। धातोरेष विहितः, धातोरेष विहितः संकीर्त धातोरित्येवं यो विहितः अर्थात् धातुः इति अधिकारी यः विहितः तस्य अर्धातुक संज्ञा भवति इति अनेन सिद्ध्यति। एवमेव रूपेण एतस्य अध्यायस्य एतस्य पादस्य च पूर्तिर्जायते। एवं अत्र विचारः तस्मिन् सूत्रे सञ्जातः। अनयैव रीत्या एतस्य अध्यायस्यापि पूर्णतः सम्पद्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्। एवं सर्वेभ्यः देवेभ्यः तत्र एतस्य विषये अत्र सर्वेभ्यः देवेभ्यः अत्र समर्प्यते। एतस्य यः विषयः एवं रूपेण एतस्य सूत्रस्य व्याख्यानं भाष्यस्य च व्याख्यानं एतदध्यायस्थस्य अत्र सञ्जातं। पुनः आगामिनि दिने चतुर्थाध्यायस्य विषये विचारः प्रचलिष्यति। अस्मिन् अध्याये तावत् धातोः विहितानां प्रत्ययानाम् उल्लेखः कृतः वर्तते। अत्रैव यत् मुख्यं सूत्रम् अधिकारसूत्रं तत् पूर्वं समागतम् आसीत् प्रत्ययः इति। अनेन तत्र अनन्तरं तत्र परश्च इति सूत्रम् अनन्तरं तत्र ये यानि सूत्राणि तत्तत् कार्यविधायकानि अर्थात् प्रत्ययविधायकानि सन्ति तेषां तत्र चिन्तनम् अत्र बहुत्र विहितं। तेन प्रकरणदृष्ट्या तिङन्तप्रकरणस्य अथ च कृदन्तप्रकरणस्य यानि यानि सूत्राणि सन्ति प्रत्ययविधायकानि तत्तत् कार्यबोधकानि तानि अत्र व्याख्यातानि भवन्ति। सर्वेभ्यो नमः।
जयतु संस्कृतम, जयतु भारत।